परिष्कुर्वान्मातः पशुपतिकपर्दं चरणराट् परा चां हृत्पद्मं परमभणितीनां च मकुटं भवाक्षे परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषितबाधो जमा प्रसूनैः सम्पर्कादमरतरुणीकुन्तलभवैः अभीष्टानां दानादनिशमपि कामाक्षीनमतां स्वसङ्गत्कङ्केणीप्रसवजनकत्वेन च शिवे त्रिधा दत्ते वार्तां सुरभिरिति पादो गिरिसुते महामोहस्तेना व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन्निजजनमनोरत्नमनिशं सरागाः शोद्रेकाः सततमपि कामाक्षीतरसा किमेवं पादौ सौ किसलयरुचिं चोरयति ते सदा समास्वाद्याश्रान्तं हृदयसुखपोतं जननि मे कृपाजाले फाले क्षणमहिषी कामाक्षीरभसात् गृहीत्वा रुन्धीधारस्तव पदयुगी पञ्जरपुटे धुनानां कामाक्षी स्मरणलवमात्रेण जडिमज्वरप्रौढिं गूढस्तिगमनैकुञ्जकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तस्तव चरणसिद्धौषधतमिदम् रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्याम् अदिततिमिराभ्यां न खरु च निदेयाभ्यां पत्या निजशिरसि कामाक्षी सततम् नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सुरागे राकेन्दुप्रतिनिधिमुखे पर्वतसुते चिराल्लभ्ये भक्त्या शमधनजनानां परिषदा मनो भृङ्गो मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षी त्रिपुरहरवामाक्षी रमताम् शिवे संविद्रूपे शशिकलचूडप्रियतमे शनेर्गत्या गत्याजितसुरवरे भे गिरिसुते यतन्ते सन्तस्ते चरणनलिनालानयुगले सदा बद्धं चित्तप्रमदकरियूधं दृढतरम् यशः सूते मातर्मधुरकवितां तन्मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रधयते सतां प्रासग्रन्थिं शिथिलयति किं किं न कुरुते प्रपन्ने कामाक्षः प्रणतिपरिपाटी चरणयोः मनीषामाहेन्द्रीं ककुभमिव ते कामपि दशां प्रदत्ते कामाक्षच्चरणतरुणादिच्यकिरणः यदीये सम्पर्के द्वितरसमरन्दा कवयतां परीपाकां दत्ते परिमलवती सूक्तिनलिनी पुरामारा रातिः पुरमजेदम्बस्तवसतैः प्रसन्नायां सत्यां तैति हिनशैलेन्द्रतनये अतस्ते कामाक्ष्वी सुरतु तरसा कालसमये समायाते मातर्मम मनसि पादाब्जयुगलम् वदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिभ्रूडे जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्षच्चरणनलिनस्तोत्र जपे नित्यं भक्त्या निखिलजगदाह्लादजनकं सविश्वेष्वां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति च्युद्रूपकलया इति पादारविन्दशतकं सम्पूर्णम्